श्रीभानुविनायकस्तोत्रम् अरुण उवाच नमस्ते गणनाथाय तेजसा पतये नमः अनामयाय आत्मने ते नमो नमः ब्राह्मणा पतये तुभ्यं जीवनां पतये नमः आखुवाहनगायैव सप्ताश्वाय नमो नमः स्वानन्दवासिने तुभ्यं सरलोकनिवासिने चतुर्भुजधरायैव सहस्रकिरणाय च सिद्धिबुद्धिपते तुभ्यं सञ्ज्ञानाथाय ते नमः विघ्नहन्त्रे तमोहन्त्रे हेरम्बाय नमो नमः अनंत विभवाय नाम रूप प्रधारिणे माया चालक सर्वेश सर्व पूज्यायते नमः ग्रह राजाय दीप्तिनाम दीप्तिदाय यशस्विने गणेशाय परेशाय विघ्नेशाय नमो नमः विवस्ते भानवेते रवये ज्योतिषांपते लम्बोदरे कदन्ताय मोहोत्कटाय ते नमः या सूर्यो विकटासोऽपि न भेदो दुष्यते कदाः भक्तिदेहि गजास्य त्वं त्वदीयां मे नमो नमः किं स्तौमि त्वां गणाधीशयोगाकारस्वरूपिणीं चतुर्धा भज स्वात्मानं खेलसिं त्वं न संशयाः एवं स्वस्य स्तुतिं श्रुत्वा विकटोरूपमादधे वामाङ्गे संज्ञया युक्तं गजवक्त्रादिचिह्नितं तं दृष्टवां प्रणनामाथा नूरुहर्षसमन्विताः तं जगादगणाधीशो वरं रुणोरुदीप्सितं त्वया इदं स्तोत्रं सर्वसिद्धिप्रदायकम् भविष्यति न सन्देहश्चिन्ति स लभेत् परं शृणुयाद्वा जपेद्वापि तस्य किञ्चिन् भविष्यति महापक्षी मम सन्तोषकारकम् इति श्रीमन्मुग्धले महापुराणे षष्ठे खण्डे अरुणकृतश्रीभानुविनायकस्तोत्रम् आपल्या समर्पण मराठी चॅनलचा व्हिडिओ आवडल्यास लाईक सबस्क्राईब व शेअर करायला विसरू नका व नवीन व्हिडिओसाठी बेल आयकॉन प्रेस करा धन्यवाद